अल्पश्रुतं श्रुतवतां परिहासधाम त्वद्भक्तिरेव मुखरीकुरुते बलान् मां यत् कोकिलः किल मधो मधुरं विरोति तच्चाम्रचारुकलिकानिकरेकहेतुः अल्पश्रुतं श्रुतवतां परिहासधाम त्वद्भक्तिरेव मुखरीकुरुते बलान् मां यत् कोकिलः किल मधो मधुरं विरोति तच्चाम्रचारुकलिकानिकरेकहेतुः अल्पश्रुतं श्रुतवतां परिहासधाम त्वद्भक्तिरेव मुखरीकुरुते बलान् मां यत् कोकिलः किल मधो मधुरं विरोति तच्चाम्रचारुकलिकानिकरेकहेतुः अल्पश्रुतं श्रुतवतां परिहासधाम त्वद्भक्तिरेव मुखरीकुरुते बलान् मां यत् कोकिलः किल मधो मधुरं विरोति तच्चाम्रचारुकलिकानिकरेकहेतुः अल्पश्रुतं श्रुतवतां परिहासधाम त्वद्भक्तिरेव मुखरीकुरुते बलान् मां यत् कोकिलः किल मधो मधुरं विरोति तच्चाम्रचारुकलिकानिकरेकहेतुः अल्पश्रुतं श्रुतवतां परिहासधाम त्वद्भक्तिरेव मुखरीकुरुते बलान् मां यत् कोकिलः किल मधो मधुरं विरोति तच्चाम्रचारुकलिकानिकरेकहेतुः अल्पश्रुतं श्रुतवतां परिहासधाम त्वद्भक्तिरेव मुखरीकुरुते बलान् मां यत् कोकिलः किल मधो मधुरं विरोति तच्चाम्रचारुकलिकानिकरेकहेतुः अल्पश्रुतं श्रुतवतां परिहासधाम त्वद्भक्तिरेव मुखरीकुरुते बलान् मां यत् कोकिलः किल मधो मधुरं विरोति तच्चाम्रचारुकलिकानिकरेकहेतुः अल्पश्रुतं श्रुतवतां परिहासधाम त्वद्भक्तिरेव मुखरीकुरुते बलान् मां यत् कोकिलः किल मधो मधुरं विरोति तच्चाम्रचारुकलिकानिकरेकहेतुः अल्पश्रुतं श्रुतवतां परिहासधाम त्वद्भक्तिरेव मुखरीकुरुते बलान् मां यत् कोकिलः किल मधो मधुरं विरोति तच्चाम्रचारुकलिकानिकरेकहेतुः अल्पश्रुतं श्रुतवतां परिहासधाम त्वद्भक्तिरेव मुखरीकुरुते बलान् मां यत् कोकिलः किल मधो मधुरं विरोति तच्चाम्रचारुकलिकानिकरेकहेतुः अल्पश्रुतं श्रुतवतां परिहासधाम त्वद्भक्तिरेव मुखरीकुरुते बलान् मां यत् कोकिलः किल मधो मधुरं विरोति तच्चाम्रचारुकलिकानिकरेकहेतुः अल्पश्रुतं श्रुतवतां परिहासधाम त्वद्भक्तिरेव मुखरीकुरुते बलान् मां यत् कोकिलः किल मधो मधुरं विरोति तच्चाम्रचारुकलिकानिकरेकहेतुः अल्पश्रुतं श्रुतवतां परिहासधाम त्वद्भक्तिरेव मुखरीकुरुते बलान् मां यत् कोकिलः किल मधो मधुरं विरोति तच्चाम्रचारुकलिकानिकरेकहेतुः अल्पश्रुतं श्रुतवतां परिहासधाम त्वद्भक्तिरेव मुखरीकुरुते बलान् मां यत् कोकिलः किल मधो मधुरं विरोति तच्चाम्रचारुकलिकानिकरेकहेतुः अल्पश्रुतं श्रुतवतां परिहासधाम त्वद्भक्तिरेव मुखरीकुरुते बलान् मां यत् कोकिलः किल मधो मधुरं विरोति तच्चाम्रचारुकलिकानिकरेकहेतुः
अल्पश्रुतं श्रुतवतां परिहासधाम त्वद्भक्तिरेव मुखरीकुरुते बलान् मां यत् कोकिलः किल मधो मधुरं विरोति तच्चाम्रचारुकलिकानिकरेकहेतुः अल्पश्रुतं श्रुतवतां परिहासधाम त्वद्भक्तिरेव मुखरीकुरुते बलान् मां यत् कोकिलः किल मधो मधुरं विरोति तच्चाम्रचारुकलिकानिकरेकहेतुः अल्पश्रुतं श्रुतवतां परिहासधाम त्वद्भक्तिरेव मुखरीकुरुते बलान् मां यत् कोकिलः किल मधो मधुरं विरोति तच्चाम्रचारुकलिकानिकरेकहेतुः अल्पश्रुतं श्रुतवतां परिहासधाम त्वद्भक्तिरेव मुखरीकुरुते बलान् मां यत् कोकिलः किल मधो मधुरं विरोति तच्चाम्रचारुकलिकानिकरेकहेतुः अल्पश्रुतं श्रुतवतां परिहासधाम त्वद्भक्तिरेव मुखरीकुरुते बलान् मां यत् कोकिलः किल मधो मधुरं विरोति तच्चाम्रचारुकलिकानिकरेकहेतुः अल्पश्रुतं श्रुतवतां परिहासधाम त्वद्भक्तिरेव मुखरीकुरुते बलान् मां यत् कोकिलः किल मधो मधुरं विरोति तच्चाम्रचारुकलिकानिकरेकहेतुः अल्पश्रुतं श्रुतवतां परिहासधाम त्वद्भक्तिरेव मुखरीकुरुते बलान् मां यत् कोकिलः किल मधो मधुरं विरोति तच्चाम्रचारुकलिकानिकरेकहेतुः अल्पश्रुतं श्रुतवतां परिहासधाम त्वद्भक्तिरेव मुखरीकुरुते बलान् मां यत् कोकिलः किल मधो मधुरं विरोति तच्चाम्रचारुकलिकानिकरेकहेतुः अल्पश्रुतं श्रुतवतां परिहासधाम त्वद्भक्तिरेव मुखरीकुरुते बलान् मां यत् कोकिलः किल मधो मधुरं विरोति तच्चाम्रचारुकलिकानिकरेकहेतुः अल्पश्रुतं श्रुतवतां परिहासधाम त्वद्भक्तिरेव मुखरीकुरुते बलान् मां यत् कोकिलः किल मधो मधुरं विरोति तच्चाम्रचारुकलिकानिकरेकहेतुः अल्पश्रुतं श्रुतवतां परिहासधाम त्वद्भक्तिरेव मुखरीकुरुते बलान् मां यत् कोकिलः किल मधो मधुरं विरोति तच्चाम्रचारुकलिकानिकरेकहेतुः